अभिवादये अहमस्मै नारायणदत्तमिश्रः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। भारत रशिया देशयोः द्विपक्षस्तरीया चर्चा अद्य। एतया चर्चया द्वयोः देशयोः मिथः मैत्री इतोपि दृढतरा स्यात् इत्याशास्यते। प्रधानमन्त्रिणं नरेन्द्र मोदिनं व्लादिमीर पुतिन इत्येतं च अन्तरा स्यात् सोत्साहं मेलनं सन्धिपरं हस्ताक्षरणम् अपि। प्रधानमन्त्री नरेन्द्र मोदी रशिया देशे द्विदिनात्मिक्याः यात्रायाः द्वितीयदिवसे भारतीयसमुदायेन सह कुर्यात् मेलनं। क्रेमलिन् इत्यत्र अज्ञातसैनिकेभ्यः अर्पयिष्यति असौ पुष्पाञ्जलिं। तत्रत्य राष्ट्रपतिना सह अपि असौ परमाणुप्रदर्शनी केन्द्रं पश्येत्। रशिया देशात् पश्चात् प्रधानमन्त्री नरेन्द्र मोदी ऑस्ट्रिया देशयात्राम् उद्दिश्य अद्य सायं प्राप्नुयात् वियना नगरम्। 40 वर्षेभ्यः परं कस्यापि भारतीय प्रधानमन्त्रिणः स्यात् एषा प्रथमा ऑस्ट्रिया यात्रा। जलौघकारणेन मुम्बईं समेत्य विविधस्थानेषु विद्यालय-महाविद्यालयाः पिहिताः। गृहात् बहिः निस्सारणाय तत्र प्रतिषेधः खपितः। उत्तराखण्डे अपि जलौघप्रभावः। अपरतः राजस्थानस्य विविधेषु भागेषु जायमाना अस्ति महती वृष्टिः। अथ क्रीडावार्तासु। विम्बल्डन् प्रतियोगितायां नोवाक जोकोविच टेलर फ्रिट्ज इत्येतौ प्राप्तौ प्रागुपान्त्यचक्रे। तत्रैव महिलैकलवर्गे रायबाकिना स्वितोलिना इत्येते अपि अन्तिमाष्टसु प्राप्तवत्यौ स्वस्थानम्। साम्प्रतं वार्ताः विस्तृतीकृताः। रशिया ऑस्ट्रिया देशयोः त्रिदिवसीययात्रायाः प्रथमे चरणे मॉस्को नगरीं प्रति उपस्थितस्य प्रधानमन्त्रिणः नरेन्द्र मोदिनः तत्रत्ये विमानपत्तने भव्यं स्वागतं जातम्। रशिया देशस्य उपप्रधानमन्त्री डेनिस मन्टुरोव इत्यसौ तावत् प्रधानमन्त्रिणः स्वागतं विहितवान्। प्रधानमन्त्री नरेन्द्र मोदी द्विदिनात्मिकीं यात्राम् उद्दिश्य रशिया देशे अस्ति। भारत-रशिया देशयोः वार्षिकद्विपक्षस्तरीय शिखरसम्मेलने असौ अद्य सम्मिलितः भवेत्। समग्रतः राष्ट्रपतिना पुतिन इत्येतेन समम् अपि तावत् द्विपक्षस्तरीया चर्चा प्रधानमन्त्रिणः अद्य एव जायेत इति ध्यातव्यम्। रशिया देशीय स्वप्रवासात् पूर्वं प्रधानमन्त्री नरेन्द्र मोदी वक्तव्यमेकं प्रकाशितवान्। असौ उक्तवान् यत् 22 वार्षिकशिखरसम्मेलनार्थं रशिया देशं प्रयामि। भारत-रशिया देशयोः मध्ये विशेषाधिकारयुक्ता सामरिकसहभागिता अस्ति इति। विगत 10 वर्षेषु एषा सहभागिता अनेकेषु क्षेत्रेषु प्रगतिपथम् आरूढा। ऊर्जा, सुरक्षा, व्यापार, निवेश, स्वास्थ्य, शिक्षा, संस्कृति, पर्यटन, जनसहभागिता क्षेत्रेषु एषा प्रगतिः अभिवृद्धा। मित्रेण राष्ट्रपतिना पुतिन इत्येतेन सह द्विपक्षस्तरीयसहयोगस्य सर्वेषां पक्षाणां समीक्षायाः अवसरः एषः सिद्ध्येत्। अथ विभिन्नेषु क्षेत्रीय वैश्विक विषयेषु तेन सह स्वदृष्टिकोणस्य संविभाजनार्थम् अवसरः एषः सिद्ध्येत्। तावत् तेन एतदपि उक्तं यत् वयं सर्वेषु क्षेत्रेषु शान्तेः, स्थिरतायाः च कृते मित्रराष्ट्रस्य भूमिकां व्यवहर्तुमिच्छामः। एषा च यात्रा मह्यं रशिया देशे उपस्थितेन भारतीयसमुदायेन सह मेलितुम् अवसरमपि प्रापयिष्यति इति। रशिया देशात् पश्चात् प्रधानमन्त्री नरेन्द्र मोदी ऑस्ट्रिया देशयात्राम् उद्दिश्य अद्य सायं वियना नगरे प्राप्नुयात्। उभयोः देशयोः राजनीतिपराः सम्बन्धाः 75 वर्षीयाः भवन्। 40 वर्षेभ्यः परं तावत् कस्यापि भारतीयप्रधानमन्त्रिणः एषा प्रथमा ऑस्ट्रिया यात्रा स्यात् इति अवधातव्यं तथ्यम्। तावत् विदेशमन्त्री डॉक्टर एस जयशंकरः अवदत् यत् रशिया देशेन सह सम्बन्धेषु बृहत्तमं परिवर्तनं वस्तुतः द्वयोः देशयोः मिथः आर्थिकसम्बन्धेषु बहुपरिष्कृतिः अस्ति। एषा च परिष्कृतिः भविष्ये इतोपि सुदृढा स्यात् इति वयं समाकलयामः इति।
A lot of other issues I touched upon, but I don't want to preempt, sort of this, because, as you know, Prime Minister Modi is going to Moscow next week. In fact, yesterday evening, President Putin mentioned to me that he's looking forward very much to that visit. So I think preparations are underway. Obviously, our discussions contributed to it, but what will come out, you will have to wait till the visit is. तावत् प्रधानमन्त्री नरेन्द्र मोदी प्रथमवारं रशियादेशस्य यात्रां नवम्बर् मासस्य 6 दिनाङ्के एकाधिक-द्विसहस्रतमे वर्षे कृतवान् आसीत्। तदा गुजरातस्य मुख्यमन्त्री सन् असौ तात्कालिकेन प्रधानमन्त्रिणा अटल बिहारी वाजपेयिना सह भारत-रशिया शिखरसम्मेलने भागं ग्रहीतुं गतः आसीत्। 19-अधिक-द्विसहस्रतमाब्दे प्रधानमन्त्रिणा नरेन्द्र मोदिना सा यात्रा सोत्साहं स्मरता उक्तमपि आसीत् यत् राष्ट्रपति व्लादिमीर् पुतिन् इत्येतेन सह तत् मम प्रथमं मेलनमासीत्। तेन तदा एतदपि उक्तमासीत् यत् एकेन लघुराज्येन सह सम्बद्धस्य मम तदा अन्ताराष्ट्रियमञ्चे अपि अपेक्षया नूतनस्य राष्ट्रपतिः पुतिन् इत्यसौ सम्मानप्रदर्शनं विहितवान् आसीत्। नूनं स्थायिनी मैत्री एवमेव द्वारम् अनावृतं विदधाति इति। प्रधानमन्त्री नरेन्द्र मोदी ह्यः प्रभृति अद्य यावत् अनुष्ठीयमाने 22 भारत-रशिया शिखरसम्मेलने भागं ग्रहीतुं तत्र रशियादेशे अस्ति। तत्रत्याः जनाः प्रधानमन्त्रिणः नरेन्द्र मोदिनः मॉस्को नगरस्य अतिमहत्त्वपूर्णयात्रायाः विषये अतीव उत्साहिताः सन्ति। भारत-रशियादेशगतं सुदृढसम्बन्धम् इतोपि दृढयितुम् एषा यात्रा अतीव महत्त्वपूर्णा प्रोच्यते। नीट इत्येतस्याः परीक्षायाः प्रश्नपत्रविषयके वादश्रवणकाले उच्चतमन्यायालयः ह्यः उक्तवान् यत् यदि परीक्षायाः पवित्रता नश्येत तर्हि परीक्षादेशः पुनरपि प्रख्यापयितुं शक्यः। यदि वयं दोषपरिज्ञाने असमर्थाः स्मः तर्हि पुनः परीक्षादेशः ख्यापनीयः एव। एनटीए इत्येतत् परीक्षां निरस्तुं गुजरातस्य 50तः अधिकसफलपरीक्षार्थिनाम् अनुरोधपरां याचिकाम् आधृत्य उच्चतमन्यायालयेन वादश्रवणं कृतम्। अत्र मुख्यन्यायाधीशः DY चन्द्रचूड इत्यसौ उक्तवान् यत् एतत् स्पष्टं यत् प्रश्नपत्रं परीक्षातः प्रागेव बहिरागतम्। प्रश्नः एषः यत् एतस्य कियान् विस्तारः आसीत् इति। एतत् अवगमनम् आवश्यकं यत् परीक्षापरः भ्रष्टाचारः तावत् केवलस्य जनद्वयस्य कारणात् सम्पूर्णा परीक्षा न निरस्तुं शक्या। वयं ज्ञातुमिच्छामः यत् एनटीए इत्येतेन अभिकरणेन प्रशासनेन च अधुना यावत् एतस्मिन् सन्दर्भे आरोपिपरिज्ञानार्थं किं कृतम् इति। अवधेयमस्ति यत् उच्चतमन्यायालयः 38 याचिकासु युगपदेव वादश्रवणं करोति स्म, यासु 34 याचिकाः विद्यार्थिभिः, अध्यापकैः, प्रातियोगिकशिक्षणसंस्थानैः, अतोपि 4 याचिकाः एनटीए इत्येतेन कृताः आसन्। अधुना एतस्मिन् प्रकरणे वादश्रवणं जुलै मासस्य 11 दिनाङ्के निर्धारितमस्ति। एतन्मध्ये CBI इत्येतेन एतस्मिन् प्रकरणे अन्वीक्षणं विधीयते अथ एतदनु अनेके च आरोपिणः निगडिताः अपि। जम्मूकश्मीरस्य कठुआ जनपदात् 50 किलोमीटर दूरस्थिते लोहाई मल्हारस्य बदनोटा ग्रामे माछेडी किण्डली मल्हार मार्गे मध्याह्ने प्रायः 3:30 सेनायाः वाहनेषु आतङ्कवादिभिः गोलिकावर्षणं कृतम्। एतस्मिन् आतङ्कपरे आक्रमणे 5 सैनिकाः हौतात्म्यं गताः। तत्रैव आतङ्किनां गवेषणायै सेनया कठुआ जनपदे वायुयानस्य सहयोगेन विशिष्ट सैनिकाः सम्प्रयुक्ताः सन्ति। तत्रैव जम्मूकश्मीरस्य भाजपादलाध्यक्षः रविन्दर रैना इत्यसौ कठुआ जनपदे अर्धसैनिकबलसमूहे विहितम् आतङ्क्याक्रमणम् आतङ्किनां भीरुभरितदुष्कृत्येन कथितवान्। सः उक्तवान् यत् सेनया प्रागपि आतङ्किनां दन्तच्छेदः कृतः अस्ति। एतस्मिन् क्रमे अपि अस्मद्वीराः सैनिकाः आतङ्किनः धराशायिनः विधास्यन्ति इति। आतंकवादियों ने एक बार फिर जम्मू कश्मीर के अंदर कायराना हमला किया है। पूरा देश अपने जांबाज वीरों के इस कर्तव्य परायणता को नमन करता है, जिन्होंने पीठ पर वार किया है। इनको इस दुस्साहस की भारी कीमत चुकानी पड़ेगी। कायर आतंकवादियों का हमारी सेना ने चुन कर पहले भी सफाया किया है और आगे भी इनके हर षड्यंत्र को विफल किया जाएगा।
झारखण्डस्य मुख्यमन्त्री हेमन्त सोरेनस्य प्रशासनं विधानसभायां विश्वासप्रस्तावं प्राप्नोत्। प्रशासनेन प्रस्तुते विश्वासमतप्रस्तावसमर्थने 45 मतानि प्राप्तानि, एतद्विरोधे च न एकमपि मतमाप्तम्। प्रशासनस्य विश्वासमतप्रस्तावग्रहणेन सहैव विधानसभाध्यक्षः रवीन्द्रनाथ महतो इत्यसौ सदनस्य कार्यजातम् अनिश्चितकालाय स्थगितवान्। झारखण्डे भाजपा इत्येतस्य दलस्य नेतारं वेदप्रकाशसिंहम् आलक्ष्य जाते गोलिकाप्रहारे विधिव्यवस्थायाः असाफल्यं सिद्धम्, अतः भाजपा इत्येतद्दलं विरोधं प्रकटितवत्। वेदप्रकाशसिंहः भाजपा इत्येतस्य दलस्य निवर्तमानः पार्षदः आसीत्, यः रांचीस्थ धुर्वाक्षेत्रे झारखण्ड विधानसभा परिसरतः किञ्चित् दूरे गोलिकाप्रहरणेन व्रणितः। अनन्तरम् असौ चिकित्सालये प्रवेशितः। भाजपा इत्येतस्य दलस्य नेता झारखण्ड विधानसभायां च विपक्षिनेता अमरकुमार बावूरी इत्यसौ एक्स इत्याख्ये पटले एकस्मिन् सन्देशे चिकित्सालयस्य आपत्कालिकसङ्केतस्य चित्राणि स्थापयन् लिखितवान् यत् एतत् चित्रं झारखण्डस्य वर्तमानस्थितिं दर्शयति। हेमन्तसोरेनद्वारा शासिते राज्ये न कश्चन अपि सुरक्षितः। भाजपा नेता सञ्जय सेठः, बाबूलाल मराण्डी इत्यसौ च विधायकगणेन सह चिकित्सालयं गत्वा वेदप्रकाशस्य परिजनान् मिलित्वा घटनायाः विषये संज्ञानं गृहीतवन्तौ। मुम्बईनगरे प्रभूता वृष्टिः जायमाना अस्ति। तत्र 300 मिलिमीटर् मितादपि अधिका वृष्टिः जाता अस्ति। मुम्बईनगरस्य वडाला जीटीबी इत्येतयोः स्थानकयोः मध्ये रेलमार्गेषु जलप्लवस्थितिः दरीदृश्यते। तत्र तावत् प्राशासनिकेषु नैजेषु च विद्यालयेषु अवकाशः अपि घोषितः अस्ति। एतेन सहैव मुम्बई विश्वविद्यालयेन सोमवासरे दूरस्थमुक्तशिक्षाकेन्द्रेण सम्बद्धाः जायमानाः सर्वाः परीक्षाः प्रभूतवृष्टिकारणात् निरस्ताः। भारतीय ऋतुविज्ञानविभागेन तावत् मुम्बई महानगरे प्रभूतवृष्टितः अतीव प्रचण्डवृष्टिः भवितुं पूर्वानुमानं प्रकटितमस्ति। एतेन सहैव तत्र समुद्रे उच्चोर्मयः अपि दरीदृश्यन्ते। एतत् सर्वं समीक्ष्य तत्र सर्वे विद्यालयाः, महाविद्यालयाः, विश्वविद्यालयाः च पिहिताः स्थास्यन्ति। समग्रतः तत्र मुम्बई महानगरे प्रभूतवृष्टितः अतीव प्रचण्डवृष्टिमालक्ष्य नारङ्गवर्णपरा सञ्चेतना ख्यापिता अस्ति। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।